सदात्मने अभूतद्वैतजालाय साक्षिणे ब्रह्मणे नमः। नमः सुरिश्रिरपद्म षण्डमार्तण्डमूर्तये पादरायण संज्ञाय मुनये समवेश्मने। नमाम्यभोगे पारसंपदं निरस्तभूतिं मनुमार्थविग्रहम् अनुग्रमुन्मृतितकाललाञ्छनम् विना विनायकमपूर्वशङ्करम् विना विनायकमपूर्वशङ्करम्। ॐ शान्ति शान्ति शान्ति। श्री गुरुभ्यो नमः। ॐ पंचपातिका विवरणे प्रस्थान त्रय भाष्यस्य समग्र रूपेण उपोद्घातः इति कृत्वा अध्यास भाष्यस्य वाक्यार्थः प्रचलति। तत्र प्रश्नः कृतः, सर्वेषु सामान्येन सर्वेषु आस्तिक्यग्रन्थेषु श्रद्धाभक्तिपुरसरादियुक्तं मङ्गलम् आचरन्त्येव शिष्टाः आचार्याः। किन्तु अस्मिन्नु महद्ग्रन्थे ब्रह्म मङ्गलाचरण अभावे तु शिष्टाचारः त्यक्तः स्यात्। मङ्गलाचरणहीनस्य ग्रन्थस्य प्रचुरप्रचारः अपि न सिद्ध्यति। यतः मङ्गलहीनं चेत् तत्र विघ्नानि बहूनि भवेयुः, अतः मङ्गलाचरणम् आवश्यकमासीत्। अत्र तद् न आचरितवन्तः, अतः अस्य को अर्थः, किं तात्पर्यं, कथं तद् ज्ञातुं शक्यते इति। ननु इत्यादि पञ्चपादिकायाम् उक्तं, ग्रन्थकरणा आदि कार्यारम्भे ग्रन्थकरणादि सर्वेषु कार्येषु आरम्भे एव मङ्गलाचरणम् आचरन्ति। आशीर्वादनमस्कारवस्तुनिर्देशात् भेदतः मङ्गलाचरणम् अस्ति इति श्रूयते। एवम् आशीर्वादनमस्कारवस्तुनिर्देशभेदतः मङ्गलं त्रिविधं भोक्तं शास्त्रादीनां मुखादिषु इत्येकत्र उक्तमस्ति। अतः आशीर्वादरूपेण नमस्काररूपेण वस्तुनिर्देशरूपेण वा मङ्गलाचरणं कर्तव्यम्। तद् शास्त्रादीनां मुखे इत्युक्ते शास्त्रादीनाम् आरम्भे एव कर्तव्यः। आदिना अन्येषु च सत्कर्मसु मङ्गलम् आचरन्ति एव शिष्टाः। एवं मङ्गलम् आदौ च भवति, मङ्गलादीनि मङ्गलमध्यानि मङ्गलान्तानि शास्त्राणि प्रथतन्ते इति महाभाष्यकारैरपि उक्तं। मङ्गलादीनि आदौ मङ्गलाचरणं, मङ्गलमध्यानि मध्ये मङ्गलाचरणं, तथैव मङ्गलान्तानि अन्ते च मङ्गलमाचरन्ति। आचार्याः केचन
त्रिविधं मंगलम आचरन्ति, त्रिषु अपि स्थानेषु मंगलम आचरन्ति। अतः तेनैव प्रथदन्ते शास्त्राणि, शास्त्राणां प्रचारः भवति, शास्त्राः अधिकं शोभन्ते, शास्त्राणां शोभा भवति, अतः अत् कर्तव्यमेव इति शिष्टाचारानुसारेण कर्तव्यम् इत्यादि यथा उक्तं तथा अत्र मंगलाचरण अभावात् कार्य अनुरूप इष्टदेवता पूजा नमस्कारादिना कार्यानुरूपमेव मंगलाचरणं भवति इति अस्तु, यथा कार्यं भवति तथा मंगलाचरणम्। यदि कार्यं बृहत् भवति चेत्, महत् कार्यं भवति चेत् मंगलाचरणोऽपि तथैव मंगलाचरणमपि अधिकं भवति, अधिकतया तत्रापि आधिक्यं दृश्यते। किन्तु ब्रह्मसूत्रादि कार्यं तु महदेव अस्ति, तथापि भाष्यकारैः मंगलं न आचरितमिति प्रश्नः। कृतमंगलाः शिष्टाः प्रवर्तन्ते, अतः कृतमंगलाः एव शिष्टाः प्रवर्तन्ते लोके। शिष्टाचारस्य नः प्रमाणं, शिष्टानाम् आचरणं च सर्वथा अस्माकं प्रमाणं लभते, प्रमाणं स्वीकुर्मः। अत एव शिष्टाचार अनुसारेण एव कर्तव्यम् आसीत्। तथा अस्य प्रयोजनं च उक्तं शास्त्रेषु, प्रसिद्धं च मंगलाचरणस्य विघ्नोपशमनं प्रयोजनं, विघ्नोपशमनं प्रयोजनं च दृश्यते। यैः मंगलाचारः क्रियते तेषां कार्येषु सर्वथा विघ्न उपशमनं विघ्नशान्तिर्भवति, अतः मंगलम् आचरणीयम्। अतः प्रारम्भे मंगलाचरणरूपेण शान्तिपाठादिकमपि क्रियते, वेदपाठे सर्वत्र शान्तिपाठः दृश्यते, ओङ्कारोच्चारण पुरसरः शान्तिपाठः, तत् तत् सर्वत्र प्रसिद्धः एव। अतः विघ्नोपशमनार्थं मंगलम् आचरणीयमेव। गत्यर्थक मगि, मगि गत्यर्थक धातुः, मगि इति एकः धातुः गत्यर्थकः, तत् गत्यर्थः मगि धातोः मङ्गेरलच् इति उणादिसूत्रस्य अन्तिमं सूत्रं, मङ्गेरलच् इति तो नुमिति मगि धातोः नुम आगच्छति, अनन्तरं मङ्कि इति भवति, ततः अलच् प्रत्ययः मङ्गलः इति। तो अन्तिम उणादिपाठे सिद्धान्तकौमुद्याम् उणादिसूत्रपाठे अन्तिमं सूत्रम् एवं भवति, मङ्गेरलच् इति। तु मङ्गधातु अलच् प्रत्ययः भवति, कर्तरि भवति, एतत् शोभनार्थं भवति इति, मङ्गलार्थं शुभार्थं भवति इति। अतः प्रचारः सम्यक् भवति इति गत्यर्थस्य सूचना, तथा ज्ञानार्थकमपि भवति, एतत् प्राप्त्यर्थकमपि भवति, यदिच्छति तत् प्राप्यते, यद् यस्य जिज्ञासा अस्ति तदपि ज्ञातुं प्रभवते इत्यादिकं सर्वं तत्र दृश्यते। अतः मङ्गलाचरणस्य प्रयोजनमपि अस्ति इति कृत्वा मङ्गलम् आचरणीयम्। महदि च निःश्रेयसप्रयोजने ग्रन्थम् आरभमाणस्य विघ्नबाहुल्यं सम्भाव्यते। हा, अयं च ग्रन्थः ब्रह्मसूत्राख्यः महदि निःश्रेयसप्रयोजनार्थं प्रवृत्तः ग्रन्थः। महदि निःश्रेयसे प्रयोजने, निःश्रेयसं प्रयोजनं तु अल्पं न, तत्तु महत्प्रयोजनं, सर्व उत्कृष्टप्रयोजनं, ततः तस्य महत्त्वं तु सर्वस्य प्रथते। निःश्रेयसप्रयोजने, निःश्रेयसप्रयोजनम् उद्दिश्य प्रवर्तमानस्य अस्य ग्रन्थस्य, ग्रन्थम् आरभमाणस्य विघ्नबाहुल्यं सम्भाव्यते। अत्र विघ्नबाहुल्यं सम्भाव्यते, यदा यथा कार्यं भवति तथा विघ्नानि अपि भवन्ति, अतः विघ्नबाहुल्यम् अत्र सम्भाव्यते, विघ्नबाहुल्यस्य सम्भावना अस्ति। अतः अवश्यं
करणीयम् मंगलाचरणं करणीयमेव। कुतः प्रसिद्धश्च श्रेयांसि बहु विघ्नानि इति, तो लोके प्रसिद्धिरस्ति श्रेयांसि बहु विघ्नानि इति सर्वे जानन्ति। श्रेयकार्येषु विघ्नानि अधिकानि भवन्ति, पुनः पुनः विघ्नानि भवन्ति इति कृत्वा विघ्नबाहुल्यं तत्र दर्शितम्। विज्ञायते च, अस्य प्रमाणं कुत्र शास्त्रे? श्रेयांसि बहु विघ्नानि इति तु अस्तु, किन्तु शास्त्रेऽस्मिन् अस्माकम् उपनिषदादिषु कुत्रापि तादृशं प्रमाणं दृश्यते वा इति प्रश्नस्य उत्तरत्वेन अग्रे एव स्वयमेव पञ्चपादिकाराः ब्रुवन्ति, विज्ञायते च तस्मादेषां तन्न प्रियं यदेतद् मनुष्या विद्युरिति। बृहदारण्योपनिषदि अस्ति, तस्माद् येषां तन्न प्रियं, येषां देवानां तद् न प्रियं, न रोचते। कुतः? किं? यदि एतद् मनुष्या विद्युः, देवेभ्यः कदापि एतद् न रोचते यत् एतद् मनुष्याः, एते मनुष्याः एतं विदुरुः इति, एतं विद्युः इति, तद् एतद् ज्ञानं ब्रह्मज्ञानं ब्रह्मविद्या वा विद्युरिति देवाः न इच्छन्ति। कुतः? यदि एते सर्वे ब्रह्मज्ञानिनः भवेयुः तथा देवानां कृते कार्यं न कुर्युः, देवकार्येभ्यः विमुखाः भवेयुः, अतः तथा मा भूत्। यतः एकस्यैव पशोः हानात् त्यागेन लोकाः दुःखमनुभवन्ति, पशु आदीनां प्रयोजनं भवति इति कृत्वा दुग्धादिप्राप्तिर्भवति, पशु आदि परिपालने तदेव उद्देशः। अतः तदा यदा तदा लोके दृश्यते तथैव देवानामपि एतद् न प्रियं भवति, यद् मनुष्याः ब्रह्मज्ञानं प्राप्य देवानामपि उपरि गच्छेयुः इति, देवानामपि उपरि गमिष्यन्ति। अतः मनुष्याः यदि ब्रह्मज्ञानं प्राप्नुयुः, ब्रह्मज्ञानं प्राप्त्वा ततः उपरि गच्छन्ति, देवानाम् उपरि गच्छन्ति, देवानां च आत्मा भवति, अहं ब्रह्मास्मि इति सर्वत्र आत्मभावेन स्थितिर् तेषां भवति। अतः ब्रह्मज्ञानात् परं कदापि ते न यागादीन् कुर्वन्ति, यदि यागादि न कुर्वन्ति चेत् देवादीनां हविषादि न प्राप्यते, अतः तेषां दुःखम्। एते तु ये यज्ञयागकर्मिणः कर्मकाण्डिनः, ते तु देवानां सेवामेव कुर्वन्तः सन्ति सर्वदा, अतः तेषु प्रीताः, देवान् भावयदानेन ते देवा भावयन्तु वः, परस्परं भावयन्त श्रेयः परमवाप्स्यथ इति गीतायां यथा उक्तं, यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। यज्ञानि आचरणीयानि, यज्ञयागादीनि आचरणीयानि, अतः यज्ञोदानं तपश्चैव पावनानि मनीषिणां, कर्तव्यानि इति मे पार्थ निश्चितम् उत्तमम् इत्यादि गीतासु सर्वत्र अस्ति। अतः एते यदि यज्ञयागादि न कुर्युः, अतः ते रुष्टाः अप्रसन्नाः देवताः अवश्यं विघ्नं कुर्युः, अतः मध्ये मध्ये विघ्नानि भवन्ति। यदा वयम् अध्ययनं स्वाध्यायादिकं कुर्मः तत्रापि विघ्नानि भवन्ति, ओ एतत् सर्वं बहु कृतं अनेन अग्रे करणीयेन किम्, आवश्यकं न इति मत्वा त्यजन्ति, अतः अन्येषु विषयव्यापृताः भवन्ति, तदा अध्ययनादिकार्यं न प्रचलति, एवमेव तपश्चर्या अनुष्ठानादिकमपि सम्यक् न प्रचलति, तत्र विघ्नं भवेत्। अतः विघ्ननिवारणार्थं भगवत्प्रार्थना, भगवद्भक्तिः, मङ्गलाचरणं, नमस्कारः, एतानि सर्वाणि साधनानि तत्तस्थाने आवश्यकानि एव, यथाक्रमम् अनुष्ठानं कर्तव्यम्।
अन्यथा प्रातःकालाद् उत्थानाद् आरभ्य सर्वं कार्यं विलंबेन भवति, समये न भवति, यदा असंतुष्टाः एव जीवने भवन्ति। तत्संतुष्टि सम्यक ज्ञानप्राप्ते च एतत् सर्वम् आवश्यकमिति पूर्व सर्वत्र ब्रह्मसूत्रे एव साधना साधनाध्याये तृतीयपादे चतुर्थपादे प्रथम चतुर्थाध्यायस्य प्रथमपादे इत्यादिषु सर्वत्र विस्तरेण अस्माभिः ज्ञातमेव। एतदेव कारणं तत्र यतः एते देवाः न इच्छन्ति मनुष्याः सम्यक् ज्ञानं प्राप्यति, अतः ते अवश्यं विघ्नं कुर्वन्ति। तेषां च यद् न प्रियं, लोकेऽपि एवमेव भवति, येषां यद् न प्रियं भवति, येषां जनानां, येषां देवतानां वा येषां केषाञ्चित् यत् कार्यं न प्रियं भवति, न रोचते, तत्तद् विघ्नन्ति इति प्रसिद्धं लोके, तदर्थं ते विघ्नं कुर्वन्ति इति प्रसिद्धं लोके, तो विघ्नं कुर्वन्तः एव सन्ति। यदि मम कार्यं न रोचते, भवतः न रोचते चेत् तदा किं कुर्युः? तब भवन्तः अवश्यं तस्य विघ्नं कुर्युः, न इच्छन्ति, एतत् कार्यं सम्यक् नास्ति, अथवा निवारणमपि कुर्युः, मा कुरु एवम् इति निवारणमपि कुर्युः। एवमेव लोके दृश्यन्ते, अतः एतत् सामान्यदृष्टिः, सामान्यज्ञानं यत् देवताः मनुष्याणां श्रेयप्राप्तिः न इच्छति, निःश्रेयसप्राप्तिर्न इच्छन्ति, यतः तेषाम् अहितं भवति, अतः ते न इच्छन्ति, अवश्यं विघ्नं कुर्युः, सामान्यनियमेन एवं भवति, लोकेऽपि तथा दृश्यते। तत्कथम् उल्लङ्घ्य, अतः किं जातम्? अत्र युक्तियुक्तं स्थापितम्, अवश्यं मङ्गलाचरणेन भवितव्यम्। तत्कथम् उल्लङ्घ्य, तत् सर्वं नियमम् उल्लङ्घ्य शिष्टाचारम् अकृतमङ्गलः, सर्वं शिष्टाचारम् उल्लङ्घ्य, शिष्टाचारः प्रचलितः, शिष्टाचारः तं शिष्टाचारम् उल्लङ्घ्य, उल्लङ्घनं कृत्वा अतिक्रम्य अकृतमङ्गलः, कृतमङ्गलः न सन्, अकृतमङ्गलः न कृतमङ्गलः, अकृतमङ्गलः, अकृतमङ्गलः सन् आचार्यः भाष्यकारः एव विस्रब्धं भाष्यकारः प्रवर्तते। कथं विस्रब्धं भाष्यकारः प्रवर्तते? कथमिति प्रश्नः पूर्वमस्ति, तत् कथम्? उल्लङ्घ्य शिष्टाचारम् अकृतमङ्गलः एव विस्रब्धं भाष्यकारः प्रवर्तते। विस्रब्धम् इत्युक्ते निर्भयं, निसङ्कोचं, किमपि विना विचारम् एवं प्रवर्तते इति दृश्यते। कुतः? मङ्गलाचरणं न कृतवान् अतः। विस्रब्धं भाष्यकारः प्रवर्तते इति कथम्? अस्य को अर्थः इति मङ्गलाचरणविषये वाक्यार्थः। इदानीं भाष्यकारः युष्मदस्मत्प्रत्ययो इत्येव आरभ्य भाष्यं चक्रुः, मङ्गलाचरणं न रचयामासुः, तत्र कारणं किम् इति ज्ञातुम् इतः परं भाष्यं प्रवर्तत, पञ्चपादिका प्रवर्तत, विवरणे पश्यतु। विवरणे पूर्वतनपृष्ठे एवमपि न व्याख्येयमिदं भाष्यं, तदुक्तम् एवमपि भाष्यं व्याख्येयं न, कुतः? मङ्गलाचरण अभावात् इत्यादि उक्तम्। अनन्तरम् अग्रे तृतीयपङ्क्तं, ननु शिष्टानां निष्ठीवनादिप्रवृत्तिः किम् अन्येन अनुसरणीये इति। यद्यद् शिष्टाः आचरन्ति तत्सर्वम् अनुसरणीयं वा न वा? शिष्टानाम् अत्यन्तम् अनुसरणीयत्वं भवति चेत् निष्ठीवनादि शिष्टैरक्रियते। निष्ठीवनमिति किं? निष्ठीवनं थूकना, थूकना, थूकना को निष्ठीवनं बोलते हैं।
तो निष्ठीवन आदि आचरन्ति, निष्ठीवन आदि अभी शिष्टा ही आचरन्ति, यत्र कुत्रापि निष्ठीवनं करोति स्थाने। तद शिष्टानाम आचरणं दृष्ट्वा तथैव अस्माभिरपि कर्तव्यं वा, शिष्टैः आचारैः निष्ठीवनं कृतं, अतः अहमपि निष्ठीवनं करिष्यामि इति मत्वा करणीयं वा न वा इति प्रश्नः। अतः यद्यद् शिष्टाः आचरन्ति तत्सर्वं करणीयमिति नियमः नास्ति। यद् यत् शिष्टाचारोऽपि शास्त्रानुसृतं भवति चेत् अनुसरणीयम्, अन्यथा नानुसरणीयम्। नो इतराणि इत्युक्तं तैतिरीयके, यानि अस्माकं सुचरितानि तानि त्वया उपास्यानि, नो इतराणि, तानि सेवितव्यानि, नो इतराणि, तो तान्येव सेवितव्यानि, नो इतराणि। यदि शिष्टैः सम्यक् आचरितं, सम्यक् इत्युक्ते अत्र अञ्जसा आचरणमिति सम्यक् आचरणं न, अञ्जसा आचरणमिति सामान्येन आचरति, समञ्जसम् आचरति, किन्तु अञ्जसा आचरणेन आचरणं न भवति। अञ्जसा आचरणं तु अन्यैरन्यैः क्रियते, किन्तु सम्यक् आचरणमित्युक्ते सदाचारः इत्यर्थः। सदाचारस्य को अर्थः? यत् शास्त्रैः प्रतिपादितं तदनुसृत्यैव आचारः प्रवर्तते चेत् स सदाचारः उच्यते। सद्भिराचरितं सदाचारः अथवा सद्रूपः आचारः, सन्नाचारः सदाचारः, सदाचारः। सद् इत्युक्ते प्रशस्ते कर्मणि, प्रशस्तकर्म चेत् तत्सत्कर्म इत्युच्यते। प्रशस्ते कर्मणि तथा गीतायामपि अस्ति, सदित्येव प्रयुज्यते, सदित्येव प्रयुज्यते प्रशस्ते कर्मणि। प्रशस्तं कर्म किम्? प्रशस्तं कर्म इत्युक्ते शास्त्रीयकर्म इत्यर्थः। अतः सदाचारः शास्त्रीयः एव भवति, सदाचारः कदापि अशास्त्रीयः न भवति एव। शास्त्रीयरूपेण सदाचारस्य आख्या न भवति, सदाचार आख्या तु शास्त्रीयव्यवहारे। अतः सद्भिराचरितं यद् शास्त्रानुसारिव्यवहारः तत्सर्वं त्वया सेवितव्यं, नो इतराणि। यदि कुत्रापि अशास्त्रीयः इव भाति, यदा अशास्त्रीयं दृश्यते, अनावश्यकं दृश्यते, तद् न त्वया आचरणीयम् इति सामान्येन तत्र उक्तः, किन्तु अस्य विशेषविचारः अपि तत्र प्रवर्तते। इदानीं तद् मनसि कृत्य विवरणकार्यैः विवरणकारे अत्र प्रश्नः उपस्थापितः, शिष्टानां निष्ठीवनादिप्रवृत्तिः, निष्ठीवनादिप्रवृत्तिरपि प्रवृत्तिरेव, प्रवृत्तित्वा शिष्टानां प्रवृत्तित्वात् आचरणीयम् अस्माभिः, तदेव भवति। यत्र यत्र शिष्टानाम् आचारः तत्र तत्र प्रवृत्तिः इति व्याप्ति स्वीक्रियते चेत् शिष्टानाम् आचारः निष्ठीवनादि भवति। अतः तदपि स्वीकुर्मः, किम् अन्येन अनुसरणीया इति न इत्युच्यते, तथा न, एवं मास्तु। किन्तु शिष्टाचारस्य नः प्रमाणमिति, आचारः धर्मः इत्येव अनुष्ठीयमानं कर्म प्रमाणं कर्तव्यम् इत्यर्थः। आचारः इत्युक्ते धर्मः इत्यर्थः अत्र। आचारः इति केवलम् आचरन्ति कुर्वन्ति इत्येव आचारः न, आचारः चरति इति आचारः, आसमन्ताचारः, किन्तु तथा आचारः न। अत्र तु आचारः इत्युक्ते सदाचारः, सदाचारस्य अर्थः धर्मः इति, यत् शास्त्रविहितं तद्धर्मः भवति। धर्मः धर्मोऽपि शास्त्रविहितः, शास्त्रविहितः एव भवति। अतः आचारोऽपि शास्त्रविहितः अनुष्ठेयः नान्यः। अतः आचारं विना किमपि प्राप्तुं न शक्नुवन्ति, पुरुषार्थप्राप्तिरेव न भवति आचारं विना। आचारहीनं न पुनन्ति वेताः इत्युक्तं शास्त्रे, भाष्ये तु उद्धृतमपि, आचारहीनं न पुनन्ति वेताः, न वेदविद् मनुदे तं बृहन्तम्, ऋग्वेद सूक्तमपि अस्ति, न अवेदविद् मनुदे तं बृहन्तम्,
वेद आचार अनुष्ठान रहितः तं बृहंदं ब्रह्म, बृहंदम इत्युक्ते बृहत्तमं ब्रह्म, तन्न मनुते न जानीते। यः वेद वेदा शास्त्रादि अनुष्ठान आचार अनुष्ठान क्रमेण यथावत आचार आचारं कुर्वन् करोति स एव ज्ञातुं शक्यते। न अवेदवित्, यः कोऽपि ब्रह्म जानाति स वेदविदेव जानाति। अवेदवित् कदापि ब्रह्म न जानाति, तस्य तु ब्रह्मज्ञान केवलं शब्दमात्रं स्यात्। शब्द तु संस्कृतादि भाषाः अधीत्य शब्दज्ञानं तु भवति, किन्तु शब्दज्ञानमात्रेण ज्ञानं तु न भवति इति अस्माभिः निश्चितमेव। अतः पूर्वं पूर्वसंस्कारेण यभ्यः अत्र ज्ञानं भवति तेषां वेदानुसारित्वं पूर्वकृतम् एव निश्चीयते। अतः अस्मिन् जन्मनि कदाचित् वेदानुसारित्वं न दृश्यते, आजन्मनः एव ते सिद्धाः ज्ञानिनः अपि दृश्यन्ते। यदि एवं चेत् पूर्वकाले तेषां पूर्वस्मिन् जन्मनि वेद आचरणं भविष्यति, सम्यक् अभविष्यत् इति चिन्तयितव्यम्। यदि वेदाचरणं न अभविष्यत् ते ज्ञानिनः न अभविष्यन्, अतः ते इदानीं ज्ञानिनः दृश्यन्ते, अतः अवश्यमेव वेदाचरणम् अभविष्यदिति स्वीकरणीयं भवति। यतः नियमः न अवेदवित् मनुते तं बृहन्तं, तं बृहन्तम् अवेदवित् न मनुते। अतः यदि मनुते चेत्, जानाति चेत् स वेदविदेव स्यात्। एवमेव आचारहीनं न पुनन्ति वेदाः, तत्तद्धर्म वर्णाश्रमविहित आश्रमविहितधर्म वर्णविहितधर्म यद् यदवस्थायां यत् कर्तव्यं तत्सर्वं न आचरन्ति चेत् वेदाः न पुनन्ति, वेदाः एतं पवित्री न कुर्वन्ति। पवित्रीकरणम् इत्युक्ते संस्कारसम्पन्नं करोति, संस्कारसम्पन्नं न करोति, संस्कारसम्पन्नः न भवेत् कदा अग्रे गन्तुं शक्यते। अतः शिष्टाचारः इत्युक्ते, आचारः इत्युक्ते धर्मः इत्येव, अनुष्ठीयमानं कर्म तदपि किं विहित अनुष्ठीयमानकर्म धर्मः इत्युच्यते। अतः तदेव अस्माकं प्रमाणं, प्रमाणमित्युक्ते कर्तव्यमित्यर्थः, यत् प्रमाणं भवति तत् कर्तव्यं भवति। ननु तदपि अस्तु, अतः मङ्गलाचरणं तु शिष्टाचारानुसारेण प्रमाणं नः, वयं स्वीकुर्मः, किन्तु प्रयोजनं किमपि नास्ति। ननु प्रयोजन अभावात् किं मङ्गलाचरणेन, मङ्गलाचरणेन किं प्रयोजनं नास्ति, प्रयोजन अभावात् मङ्गलाचरणं किमर्थं कर्तव्यं। प्रयोजनम् अनुद्दिश्य मन्दोऽपि न प्रवर्तते, प्रयोजनं विना कोऽपि न प्रवर्तत इति मङ्गलाचरणस्य प्रवृत्तिरपि मास्तु प्रयोजनाभावात्। ग्रन्थलेखने तु प्रयोजनमस्ति, किन्तु मङ्गलाचरणे प्रयोजनं न दृश्यते इति संशयः चेत् तत्र उक्तं ना इत्याह एवं मा चिन्तयत, कुतः मङ्गलाचरणे प्रयोजनमस्ति एव। किं प्रयोजनं? तदेव स्पष्टं प्रयोजनं दृश्यते, मङ्गलाचरणस्य विघ्नोपशमनं प्रयोजनं, विघ्नानाम् उपशमनं प्रयोजनं दृश्यते न इत्याह इत्यादि विवरणे। ननु अत्र विघ्न एव नास्ति अल्प आरम्भत्वादिति, अत्र विघ्नः एव नास्ति, विघ्नः नास्ति इति कुतः? अल्प आरम्भत्वात्, अल्पीये कार्ये विघ्नः न भवति, विघ्नः इति पुल्लिङ्गे वर्तते, अल्पीये कार्ये विघ्नः न भवति, तु विघ्नः एव नास्ति, विघ्नः एव नास्ति अस्मिन् कर्मणि, अस्मिन् कार्ये, कुतः? अल्प आरम्भत्वात्। हा, इदं कार्यम् अल्पीयत् कार्यम्, अतः अत्र विघ्न आरम्भः विघ्नः नास्ति एव,
तदपि न ना इत्याह इदं कार्यं तु महत्कार्यं वर्तते महदि च निःश्रेयस प्रयोजने ग्रंथम आरभमाणस्य निःश्रेयस प्रयोजन रूपम इदं कार्यं महत् ग्रंथम आरभमाणस्य तस्मिन् कर्मणि ग्रंथम आरभ्यते इदानीं महत्कार्ये आरब्धव्ये विघ्नोपशमनं कर्तव्यम् ननु संभावना मात्रात् न प्रवृत्तिर् विघ्नशान्तये किन्तु निश्चयादित्यत्र आह केवलं विघ्नाः अग्रे भविष्यन्ति इति संभावनां कृत्वा केवलं संभावना इत्युक्ते कल्पना ऊहनं केवल ऊहनं कृत्वा तस्य निवारणार्थं विघ्न विघ्न उपशान्त्यर्थं प्रवृत्तिः मास्तु किन्तु अवश्यमेव नूनं संभावना तु भवति एव संभावना मात्रात् न प्रवृत्तिः संभावना मात्रात् न प्रवृत्तिः किन्तु निश्चयात् कुतः निश्चयः श्रेयांसि बहु विघ्नानि इति लोहे लोके प्रसिद्धिरस्ति लोकाः जानन्ति एव वदन्तः सन्ति श्रेयांसि बहु विघ्नानि बहु श्रेयांसि बहु विघ्नानि श्रेयांसि कार्याणि बहु विघ्नानि भवन्ति एवं भवति इति अतः निश्चयः एव तत्रापि प्रमाणमस्ति ननु लोकप्रसिद्धिर्निर्मूला न विघ्ननिश्चयहेतुः पुनः प्रश्नः लोकप्रसिद्धिमात्रेण कथं वक्तुं शक्यते लोकाः कदाचित् किमपि किञ्चित् वदन्ति तेषाम् इष्टं यद्भवति तद्वदन्ति ते तु युक्तियुक्तं प्रमाणरूपेण न चिन्तयन्ति प्रमाणरूपेण निश्चयं कृत्वा एव लोकाः वदन्ति इति प्रमाणं न यदिष्टं तद्वदन्ति अतः यद् तेभ्यः रोचते यस्मिन् काले यद् रोचते तदेव ते वदन्ति अतः लोकः इति स्वतन्त्रं प्रमाणं न इति भाष्यकारैरपि उक्तं भाष्य ब्रह्मसूत्रभाष्ये लोकः इति स्वतन्त्रं प्रमाणं लोकप्रसिद्धिर्निर्मूला यदि चेत् यदि लोकप्रसिद्धेः शास्त्रमूलत्वं न लभ्यते तदा चेत् तस्य प्रमाणत्वं न सङ्गच्छते अतः लोकप्रसिद्धिनिर्मूला न विघ्ननिश्चयः निर्मूला लोकप्रसिद्धिः मूलरहिता लोकप्रसिद्धिः तेन विघ्ननिश्चयः न भवति विघ्नं भवेत् लोकाः वदन्ति इति विघ्नं भवेत् तथा नास्ति इत्यतः आह अस्याः लोकप्रसिद्धेः मूलमपि अस्ति मूलप्रमाणमपि अस्ति कुत्र वृदारण्यके एव दृश्यते तस्मादेषां तन्न प्रियं यदेतत् मनुष्या विद्युरिति तस्मात् एषां तन्न प्रियम् अस्य अर्थः कृतः इत्येवं विज्ञायते च इति विज्ञायते च उपनिषदि बृहदारण्योपनिषत्ति इति उद्धारः कृतः अत्र उपसंहरति तत्कथमिति अन्ते उपसंहरति तत्कथम् उपसंहरति इत्युक्ते प्रश्नस्य उपसंहारः इतः पूर्वं ननु च इति आरभ्य ननु च इति आरभ्य तत्कथम् उल्लङ्घ्य शिष्टाचारम् अकृतमङ्गलः एव विस्रब्धं भाष्यकारः प्रवर्तते इत्यन्तम् आक्षेपः अस्य मङ्गलाचरण अभावः मङ्गलाचरण अभावस्य उपरि आक्षेपः आक्षेपस्य अत्र परिसमाप्तिः इति एव उपसंहरति इत्यर्थः भाष्यकारः कथं प्रवर्तते विस्रब्धं भाष्यकारः कथं प्रवर्तते सामान्यलोकानामिव भाष्यकारास्तु महान्तः विद्वांसः आचार्याः ते तु कथम् एवं प्रवर्तन्ते इति प्रश्नः अस्य समाधानं तु अग्रे भविष्यति विवरणे पश्यन्तु सर्वदा सर्वकार्येषु नास्ति तेषामङ्गम् अमङ्गलम् येषां हृदिस्थो भगवान् मङ्गलायतनं हरिः इति स्मृतेः इयमपि एका स्मृतिः लभ्यते
सर्वदा सर्वकार्येषु नास्ति तेषाम् अमंगलम् येषाम् हृदिस्थः भगवान् मंगलायतनम् हरिः मंगलायतनः हरिः मंगलस्वरूपः मंगलाश्रयः स भगवान् हरिः येषाम् हृदि स्थितः येषाम् हृदये स्थितः ये भगवन्तं मंगलायतनं हरिं हृदये स्थापयन्ति हृदये चिन्तयन्ति ध्यायन्ति तेषां सर्वदा सर्वकालेषु सर्वकार्येषु अमंगलं नास्त्येव अतः मंगलायतनो हरि मंगलं भगवान् विष्णु मंगलं गरुडध्वजः इत्यादि रवेस्ति तो मंगला स्वरूप एव मंगलाचरण रूपेण एव क्रियते तत् अतः भगवान् स्वयं मंगलस्वरूपः तस्य भगवतः स्मरणात् स्मृतेः मंगलं स्वयमेव भवति अतः हरि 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 विष्णुर् विष्णुर् विष्णुः नमः परमात्मने इत्यादि संकल्पे अपि अस्ति विष्णुर् विष्णुर् विष्णुः त्रिहि विष्णु स्मरणात् मंगलं भवति इति सर्वं शुद्धं भवति इति अतः विष्णुर् विष्णुर् विष्णुः इति स्मृत्वा अनन्तरं संकल्पादिकं कुर्वन्ति इति स्मृतेः शिष्टाचार प्रतिपालनाय विघ्नोपशान्तये च इदमेव पुनः पुनः उच्यते शिष्टाचार प्रतिपालनाय शिष्टाचारस्य प्रतिपालनं कर्तव्यम् अनुपालनं कर्तव्यं तदर्थं विघ्नोपशान्तये च विघ्नानाम् उपशान्तये च शिष्टाचार परिपालनाय तथा विघ्ना उपशान्तये च विशिष्ट देवता तत्व अनुस्मरण लक्षणं मंगलाचरणं कृतमित्याह भवन्तः न पश्यन्ति कथं भगवन्तः भाष्यकाराः मंगलं मंगलाचरणं आचरितवन्तः इति भवन्तः न पश्यन्ति अस्माकं तु दृश्यते ते मंगलम् आचरितवन्तः कथम् इति इदानीं उद्घाट्यते तत्र अत्र शिष्टाचारपरिपालनपूर्वकं विघ्न उपशान्ति भविष्यत्काले विघ्नाः न भवेयुः इति मत्वा विघ्नोपशान्तये विशिष्टदेवतात्व अनुस्मरणलक्षणं कथं कारं मङ्गलाचरणं भवति अत्र विशिष्टदेवता सामान्यदेवता न सामान्यदेवताः त्रयत्रिंशद्देवाः भवन्ति सामान्यदेवताः किन्तु अत्र विशिष्टदेवता का सा देवता तत्त्वरूपदेवता आत्मतत्त्वरूपदेवता प्रत्यगात्मरूपदेवता ब्रह्मरूपदेवता अतः विशिष्टदेवतातत्त्व देवतायाः स्वरूपमपि देवता स्वयं इति देवता प्रार्थिता प्रार्थिता देवता इति सर्वान् विघ्नान् या विघ्नानां उपशमं कुर्यात् तथा चेत् देवतायाः स्वरूपज्ञानेन तु अत्यन्तं मङ्गलं भवति एव कुतः देवता एव स्वयं विघ्नानाम् उपशान्तिं करोति सामान्यदृष्ट्या तथा चेत् देवतायाः स्वरूपज्ञाने अस्माकमपि स्वरूपज्ञाने सर्वजगतः स्वरूपज्ञाने मङ्गलं भवति इति किमु वक्तव्यम् अवश्यं तत्र मङ्गलं भवति अतः अत्र भगवान् भाष्यकारः विशिष्टदेवतातत्त्व अनुस्मरणलक्षणं विशिष्टदेवतातत्त्वस्य अनुस्मरणरूपं मङ्गलाचरणं कृतम् इत्याह अत्र मङ्गलाचरणं कृतं भाष्यकारैः मङ्गलाचरणं कृतमेव अतः अत्र उच्यते कथं कृतमिति अग्रे वक्ष्यति किं तत्र प्रमाणमिति तत्र प्रमाणं किं भगवान् भाष्यकारः अत्र कथं मङ्गलमाचरितवान् अत्र किं प्रमाणम् इत्युक्ते भाष्यकारस्य वाक्यं किमिति प्रश्नः अतः आह युष्मदस्मदादीनि इति इति अत्यन्तमेव न युष्मदस्मदादीनि
सिद्धि इति इत्यन्तमेव भाष्यं प्रमाणम् इत्यर्थः मंगलाचरणम् इति वा इत्यन्तं भाष्यं प्रमाणम् यदा युष्मदस्मत् प्रत्ययगोचरयोः इति आरभ्य यद् भाष्यं वर्तते तदेव भाष्यं अस्मिन् मंगलाचरणे प्रमाणं शोभते कथं तदेवं भवति मंगलाचरणे प्रमाणं युष्मदस्मत् भाष्यमेव अतः युष्मदस्मत् प्रत्ययगोचरो इत्यादि वाक्यानि स्मृत्वा एव मंगलाचरणं भवति एव कथं तत्र तु मंगलाचरणवाक्यं किमपि न दृश्यते न अथ शब्दः न ओङ्कारः किमपि न दृश्यते तथापि तद् मंगलाचरणाय भवति इदानीं कथं भवति इति पञ्चपादिककाराः स्वयं साक्षात् भाष्यकाराणां शिष्याः पद्मवताचार्य स्वयमेव उद्घाटयन्ति अवश्यमेव तस्मिन् विषये तैभिः सार्धं चर्चा अवश्यमेव जाता स्यात् अन्यथा तु कथं ज्ञातुं शक्यते एते तु शिष्याः पद्मवताचार्याः अन्येपि शिष्याः सन्ति तो भाष्यकारान् प्रति अयं प्रश्नः पृष्टः एव स्यात् तु कथं भवद्भिः आचार्यैः तत्र अस्मिन् भाष्ये ब्रह्मसूत्रभाष्ये मङ्गलं न आचरितमिति मङ्गलाचरणस्य विरोधिनः न सन्ति भाष्यकाराः यतः अन्यत्र उपनिषत्सु भगवद्गीतायां सर्वत्र मङ्गलम् आचरितवन्तः भगवद्गीतायां मङ्गलाचरणं भाष्यात् पूर्वं नारायणपुरो व्यक्तात् अण्डमव्यक्तसम्भवम् इत्यादि नारायणस्मरणेन मङ्गलाचरणमस्ति तथैव कठोपनिषति नचिकेतसे च यमरूपगुरोः नचिकेतरूपशिष्यस्य स्मरणरूपेण मङ्गलाचरणं बृहदारण्यकोपनिषदे नमो ब्रह्मादिभ्यः ब्रह्मविद्यासम्प्रदायकर्तृभ्यः इत्यादि मङ्गलाचरणमस्ति एवमेव तैत्तरीयोपनिषदि अपि मङ्गलाचरणं दृश्यते माण्डुक्यकारिकाभाष्ये प्रज्ञानांशप्रदानैः इत्यादि मङ्गलाचरणमस्ति सर्वत्र मङ्गलाचरणं तत्र माण्डुक्यभाष्ये एव भाष्यकारैरपि उक्तम् आचार्यस्मरणम् आचार्यनमस्कारः सर्वप्रयोजनाय भवति शुभकर्माणि आचार्यस्मरणमस्तु अतः मङ्गलमाचरणीयमिति तैरेव उक्तं वाचा एवम् अवादिषु तत्र मङ्गलमाचरणीयमिति अतः आचार्यस्मरणादिरूपं मङ्गलमाचरणीयमिति उक्तमेव अतः मङ्गलाचरणस्य विरोधिनः आचार्याः न सन्ति इति स्पष्टं तथा चेत् अत्र अस्मिन् ब्रह्मसूत्रे कथं न मङ्गलमाचरितवन्तः मङ्गलाचरणश्लोकं न कृत न रचयां चक्रुः कथम् अतः प्रश्नः आगच्छति सामान्येन उत्तरं भवति एव पञ्चपादिकायाम् अत्र उच्यते युष्मदस्मदादि इत्यादि युष्मदस्मद् इति आदि इति आरभ्य युष्मदस्मद् इति आरभ्य तद्धर्माणामपि सुतरामितरेतरभावानुपपत्ति इत्यन्तं भाष्यम् इत्यन्तमेव भाष्यम् इत्यन्तं भाष्यं मङ्गलाचरणमेव इति युष्मदस्मत् प्रत्ययगोचरयोः विषयविषयिणोः तमप्रकाशवद्विरुद्धस्वभावयोः इतरेतरभाव अनुबद्धौ सिद्धायां तद्धर्माणामपि सुतराम् इतरेतरभाव अनुपपत्तिः इति प्रथमं वाक्यं प्रथमं वाक्यं तदेव मङ्गलाचरणम् इति तत् कथं भवति इति अग्रे उद्घाट्यते अस्य च अयमर्थः भवन्तः अत्र मङ्गलाचरणं न पश्यन्ति किन्तु वयं तु पश्यामः कथम् अस्य च अयमर्थः अस्य भाष्यस्य अयमर्थः सर्वोपप्लवरहितो विज्ञानघनः प्रत्यगर्थः इति सर्व उपप्लवरहितः सर्वदोषरहितः उपप्लव इत्युक्ते दोषः सर्वदोषरहितः विज्ञानघनः विज्ञानसान्द्रः विज्ञानसारिष्ठः विज्ञानरूपः ज्ञानमेव स्वरूपम् यस्य ज्ञानसान्द्रं तत् ब्रह्मणः स्वरूपं यदा लवणं तु लवणसारं भवति लवणघनं भवति एवमेव शर्करा
आदिकं तद् मधुरं चेत् मधुरसारं भवति, तस्य अन्तः बहिः सर्वं तद् मधुरमेव भवति। अतः एवमेव विज्ञानघनः लवणघनवत् विज्ञानघनवः। तो विज्ञानघनः प्रत्यगर्थः, अयं प्रत्यगर्थः इत्युक्ते प्रत्यगात्मा, प्रत्येक अर्थः सर्वोपप्लवरहितः विज्ञानघनः अत्यन्तमङ्गलरूपः, मङ्गलस्वरूपः एव प्रत्येकात्मा। तदा तत् कथञ्चन परमार्थतः एवं भूते वस्तुनि रूपान्तरवद् अवभासो मिथ्या इति कथयितुम्। हाँ, सह प्रज्ञानघन प्रत्येगात्मा प्रत्येकर्थः कथञ्चन केनापि प्रकारेण किमपि कारणं तत्र स्यात्, केनापि कारणेन परमार्थतः एवं भूते वस्तुनि, परमार्थस्वरूपे तु सर्वोपप्लवरहितः प्रज्ञानघनः अयमेव अस्य रूप इदमेव रूपं भवति। अतः स्वरूपे एवं भूते, परमार्थतः एवं भूते प्रत्येगात्मनि वस्तुनि वास्तविकरूपे आत्मनि रूपान्तरवद् अवभासः, रूपान्तरमिव प्रतिभाति, रूपान्तरमिव अनुभवः जायते। अयं तु विज्ञानघनः नास्ति, अहं विज्ञानघन नास्मि, अयं तु अविज्ञानघनः इत्युक्ते अज्ञानी अस्मि, अन्धोऽस्मि, बधिरोऽस्मि, मूकोऽस्मि, मन्दप्रज्ञो अस्मि इत्यादि विचारः भवति, इत्यादि रूपान्तर अवभासः, अन्यरूपेण अवभासः। स अवभासः मिथ्या इति कथितुम्, स अवभासः मिथ्या इत्युक्ते इदानीम् अन्यरूपेण स्वरूपस्य स्वीकरणं सम्यक् नास्ति, अन्यरूपेण स्वरूपग्रहं तु मिथ्या एव, स्वरूपग्रहस्तु यथार्थता भवतु, यथार्था चेत् सम्यक् अस्ति, अन्यस्य अन्यरूपग्रहणेन किं भवति, अमङ्गलमेव भवति। अतः अस्य स्वरूपस्य प्रदर्शनेन, यथार्थस्वरूपप्रदर्शनेन अत्र मङ्गलमेव आचारयां चक्रुः भाष्यकारः, तद् मङ्गलमेव आचरितवन्तः। अतः मिथ्या इति कथयितुं, मिथ्या इत्युक्ते इदं यत् सर्वं दुःखं दृश्यते तद् सम्यक् नास्ति, दुःखायते इव वास्तविकरूपेण दुःखं नास्ति इत्युक्ते मङ्गलमेव भवति। मङ्गलाचरणे किम्, आशीर्वचनरूपमङ्गलाचरणे दुःखं मास्तु, पीडा मास्तु, स्वस्तिरस्तु, भद्रं ते अस्तु इत्यादि एव भवति। इत्युक्ते भद्रं ते अस्तु इत्युक्ते को अर्थः, दुःखं मास्तु इत्येव अर्थः, दुःखस्य अनुभवः मास्तु, त्रिविधदुःखशान्तिरस्तु, शान्तिर्शान्तिर्शान्तिः इत्युक्ते। एवमेव अत्रापि एतत् सर्वं यदनुभूयते लोके अध्यासरूपेण तत्सर्वं मिथ्या इति निश्चितं चेत् तस्य को अर्थः, सर्वप्रकारदुःखोपशमः एव अर्थः। अतः तेन प्रकारेण विशिष्टरूपतया सामान्यमङ्गलाचरणं न, एतत्तु अतिविशिष्टं मङ्गलाचरणं। तद् अन्यपरादेव भाष्यवाक्यात् निरस्तसमस्तोपप्लवं चैतन्येकतानम् आत्मानं प्रतिपद्यमानस्य कुतो विघ्नोपप्लवसम्भवः। अतः एव मङ्गलाचरणमेतत्। कथं तद् अन्यपरादेव भाष्यवाक्यात्, भाष्यवाक्यं तु शब्दैः पश्यामः तर्हि अन्यपरमेव दृश्यते, तु तदन्यपरादेव युष्मदस्मत्प्रत्ययगोचरयोः इत्युक्ते तत्र मङ्गलपरः शब्दः एकः अपि नास्ति, अथ शब्दो वा ओंकारशब्दो वा शं शब्दो वा स्वस्तिशब्दो वा भद्रशब्दो वा किमपि नास्ति, किन्तु अन्यपरादेव अर्थात् मङ्गलाचरणं भवति, अर्थात् तदन्यपरादेव वाक्य भाष्यवाक्यात्
निरस्त अन्यपरादित्युक्ते वाचनिकतया अन्यपरत्वं भाति, किंतु अर्थात स्वस्तिरेव सुखमेव सुखरूपमेव। अतः भाष्यात् एवं विद भाष्यात् निरस्त समस्त उपप्लवम्। हाँ, निरस्ताः समस्ताः उपप्लवाः यस्मात् निराकृताः, उपप्लवा इत्युक्ते दोषाः, यद् उत्थापिनः दोषाः भवन्ति, ये ते दोषाः निरस्ताः। तो वाक्याद् निरस्त समस्त उपप्लवम्, सर्वोपप्लवम्। यदद् रूपं चैतन्य एकदानम्, चैतन्य मात्र स्वरूपम्, विज्ञान घन इत्युक्ते चैतन्य मात्र स्वरूपम्, चैतन्य आत्म स्वरूपम्, आत्मानम्। कीदृशम् आत्मानम्? एतादृशं चैतन्य एकदान स्वरूपम् आत्मानम्, सर्वोपप्लव रहितम् आत्मानम्, यदा चिन्तयामः ध्यायामः तत्र मङ्गलं भवति एव। मम स्वरूपं तु सर्वोपप्लव रहित स्वरूपम् इति ध्यायामि चेत् किं भवति? मम तु आनन्दः जायते एव। तु मङ्गलाचरणं स्वस्तिवचनं श्रुत्वा यदा आनन्दः जायते, तथैव एवं मत्वापि आनन्दः जायते एवं सर्वे अनुभूयते। अतः अत्र मङ्गलाचरणम् अवश्यमेव कृतं दृश्यते। ते चैतन्य एकदानम् आत्मानं प्रतिपद्यमानस्य अस्य साधकस्य, प्रतिपद्यमानस्य मम, अहं तु एवं प्रतिपद्ये, यदि एवं प्रतिपद्ये प्रतिपद्यमानस्य मम एवमेव अनुभवः, अहं चैतन्यात्मस्वरूपः, मम दुःखं नास्त्येव खलु इति निश्चितः चेत् कुतः विघ्नोपप्लवसम्भवः? अत्र विघ्नः कुतो आगमिष्यति? विघ्नस्य कथैव नास्ति। विघ्नो नाम यद्भवति तद् तु अमङ्गलं भवति इति ज्ञातम्, अस्तु ज्ञातं तथा, किन्तु अत्र तु अमङ्गलस्य कथैव न भवति। कुतः? सर्व आत्मस्वरूप सर्वव्यापक परमानन्दस्वरूपम् आत्मानमेव स्वयं ज्ञात्वा सर्वविघ्न उपशान्तः भवति, विघ्न उपप्लवसम्भव। विघ्नस्यापि स्वरूपं स्वयमेव भवति। विघ्नं यदि विघ्नः अस्ति चेत् तस्यापि स्वरूपं स्वयमेव भवति। अतः विघ्न उपप्लवसम्भवः अत्र कुतः आयाति? कुतोऽपि नायाति। तस्मात् एवं चिन्तयन्तु, इदानीं मङ्गलाचरणं कृतम् इति विषये संशयः एव नास्ति। युष्मदस्मदादि इत्यादि शब्दैः मङ्गलाचरणं कृतमेव, इत्तु अतिविशिष्टं मङ्गलाचरणं, सामान्यमङ्गलाचरणं न, विशिष्टं मङ्गलाचरणं। ये तु गम्भीरतया चिन्तयन्ति, भाष्यवाक्यानाम् अर्थं चिन्तयन्ति, तेषाम् इदं मङ्गलाचरणमिति ज्ञानाय कोऽपि क्लेशः न भवति। अतः तस्मात् एवमेव मङ्गलाचरणं कृतम् इति ज्ञात्वा, तस्मात् अग्रणीः शिष्टाचारपरिपालने भगवान् भाष्यकारः। पश्यन्तु कथं बहु वदन्ति, तेषाम् आतरः, श्रीचरणानां पद्मपादाचार्याणाम् आतरः कथं वर्तते इति। तस्मात् अग्रणीः शिष्टाचारपरिपालने भगवान् भाष्यकारः, भगवान् भाष्यकारः अस्माकं गुरवः, अग्रणीः अग्रे गच्छन्ति, ते अग्रे एव, अग्रणी इत्युक्ते ये अग्रे नयन्ति इति अग्रणी, शिष्टाचारपरिपालने ते अग्रणीः, ते तु शिष्टाचारपरिपालनं न कृतवन्तः इति कथं वक्तुं शक्यते? भगवान् भाष्यकार अग्रणीः शिष्टाचारपरिपालने। अतः मङ्गलाचरणमपि अभवत् इत्येव चिन्तनीयम्। अत्र एव विवरणे पश्यन्तु, कथमिदं विशिष्टदेवता अनुस्मरणं गमयति इति। तत्र
देवता स्मरणेन मंगलाचरणं कर्तव्यमिति सामान्य सामान्य प्रचार सर्वे सामान्यमेवमेव कुर्वन्ति देवता नमस्कार रूपेण मंगलाचरणं भवति इति अत्र विशिष्ट देवता अनुस्मरणं कथं गमयति इदं वाक्यं इदं भाष्यं विशिष्ट देवता अनुस्मरणं कथं गमयति इव इति वदन्तु उच्यता तत् कथं गमयति इति उच्यता इति पृष्टे तत्राः अस्य अयमर्थः युष्मदस्मद इत्यादि वाक्ये विशिष्ट देवता अनुस्मरणं वयं तु न पश्यामः इति पूर्वपक्षिणः वयं तु न पश्यामः कथं युष्मदस्मद् प्रत्यय विषये इत्युक्ते अत्र देवता नाम किं युष्मदस्मद् प्रत्ययगोचरयोः विषयविषयिणोः इत्येव अस्ति देवतास्मरणं तु नास्ति अतः कथं गमयति इति स्वयमेव उच्यतामित्युक्ते अस्य च अयमर्थः इति श्रीचरणाः स्वयमेव वदन्ति अयमर्थः एवमर्थः स्वीकरणीयः तत्र ननु नेह विशुद्ध आत्मतत्त्वदेवता अनुस्मर्यते किन्तु अध्यास अभावो वर्ण्यत इति ओहो अत्र तु पुनः विशुद्ध आत्मतत्त्वदेवतायाः अनुस्मरणमपि न दृश्यते युष्मदस्मत् प्रत्ययगोचरे विषयविषयिणोः इत्युक्ते अध्यासस्य स्वरूपमेव सूचयति अध्यासस्य स्वरूपं सूचयति विशुद्धदेवता स्मरणं कुत्र नेह विशुद्ध आत्मतत्त्वदेवता अनुस्मर्यते कुतः अनुस्मर्यते नेह अनुस्मर्यते देवता नाम कुत्र अस्ति युष्मदस्मत् प्रत्ययगोचरे वाक्ये इति नास्ति किन्तु अध्यास अभावो वर्ण्यते किं वर्ण्यते अत्र अध्यासस्य अभावः अध्यासस्य स्वरूपं तस्य अभावः तदेव वर्ण्यते अत्र विशुद्धदेवता नमस्कारवर्णनं तु नास्ति अतः पुनः कथं भवति अत्र मङ्गलाचरणं कथं भवति सत्यं सत्यं भवता यदुक्तं सत्यमेव स्वीकुर्मः तादर्थ्येन तत्त्वमपि अनुस्मर्यत इत्याह किन्तु अध्यास अभाववर्णनेन अत्र तादर्थ्येन तादर्थ्येन इत्युक्ते अध्यास अभाववर्णनेन अथवा अध्यास अभाववर्णनद्वारा विशुद्ध आत्मतत्त्ववेदनाय अनुस्मर्यत एव तत्त्वमनुस्मर्यत एव अध्यास अभावेन किं जायत आत्मतत्त्वज्ञानं जायेत तत्त्वज्ञानं भवति ज्ञानेन अध्यासस्य हेतोः अज्ञानस्य निवृत्तिः अनन्तरं ज्ञानं भवति अयमेव क्रमः अतः अध्यास अभाव उपवर्णनेनैव तत्त्वज्ञानमपि अनुस्मर्यते इति चिन्तयितुं शक्नुमः एवमेव युष्मदस्मत् प्रत्ययगोचरयोः इत्यादि वाक्ये आदिमवाक्ये युष्मदस्मत् प्रत्ययगोचरित्यारभ्य सुतराम् इतरेतरभाव अनुपपत्तिः इत्यन्तं यद्वाक्यं भाष्यमस्ति तत्र मङ्गलाचरणम् अभवतेव ननु अन्यपरत्वात् देवता अनुस्मृतिर् अविवक्षिता न कार्यकारी इति अन्यपरत्वात् देवता अनुस्मृतिर् अविवक्षिता अत्र युष्मदस्मत् प्रत्ययगोचरोः इत्यादि वाक्यम् अन्यपरमस्ति अन्यपरम् इत्युक्ते अध्यासभावनिरूपणपरम् अन्यपरवाक्ये देवता अनुस्मृतिः अविवक्षिता एव देवता अनुस्मृतिः अत्र विवक्षिता नास्ति देवता अनुस्मृतेः विवक्षा अत्र अस्मिन् वाक्ये नास्ति एव अतः न कार्यकारी कार्यकारी इत्युक्ते मङ्गलाचरणम् अस्माद् वाक्यं भवति इति भवन्तः वदन्ति तद् स्वीकर्तुं न शक्नुमः अनेन वाक्येन तत् न सम्भवति अतः न कार्यकारी कार्यं कर्तुम् अयम् इदं वाक्यं न प्रयुक्तं स्यात् न इत्याह ततः एव अग्रे अपि उक्तम् अत्र किं भवति मङ्गलाचरणे साक्षादेव मङ्गलाचरणं कर्तव्यमिति नियमः नास्ति अर्थादपि मङ्गलं भवति एव अतः अर्थज्ञानेन यद् मनसि स्फुर्यते तदपि मङ्गलाय भवति चेत् मङ्गलाचरणम् अस्ति एव इति ज्ञातुं शक्यते
अतः साक्षात् शब्दैरेव मंगलम् आचरणीयम् इति नियमः न। बहवः कवयः तेषां मंगलाचरणे अर्थात् मंगलाचरणं कृतवन्तः, लक्षणा मंगलाचरणं अन्यपरशब्दैः अन्यपरेणापि मंगलाचरणं कृतवन्तः, अतः साक्षात् एवमेव भवतु इति नियमः नास्ति। साक्षात् अस्ति चेत् सम्यक् अस्ति, किन्तु नास्ति चेदपि कवयः तेषां कविकौशलेन अन्यार्थेभ्यः श्लोकेभ्यः अपि मंगलाचरणम् आचरन्ति। अन्यार्थाः श्लोकाः किन्तु अर्थात् विचिन्तनेन मंगलाचरणमेव भवति। शिवांगे खेलन्तीं शिवशिरसि गङ्गालहरिगां समुद्यद्गम्भीरध्वनिभिर इत्यादि एकः श्लोकः इदानीं स्मरामि। तत्र किं भगवतः ईश्वरस्य परमेश्वरस्य शिवस्य जटायां गंगा वर्तते, गंगायाः ध्वनिः अतीव घोरा ध्वनिः भवति, जटायां स्थिता गंगा, गंगादेवी। तां गंगादेवीं दृष्ट्वा भगवतः परमेश्वरस्य वामभागे पार्वती, शिवपार्वती, पार्वती वामभागे स्थिता, इदानीं गङ्गां पश्यति, ओहो अहं तु अत्र उपविशामि, एषा तु गङ्गा शिवस्य जटायाम् अन्तः शिवस्य शिरसि उपविशति इति असूयाभावेन पश्यति सा पार्वती पश्यति। एवं स्त्रीणां स्वभावः, यदा गङ्गा तु शिवस्य शिरसि उपरि वर्तते, अयं तु शिवप्रियतमा सती अपि अत्रैव शिवस्य पार्श्वे एव उपविशामि, मम तु कष्टम् अनुभूयते इति चिन्तयित्वा घूर्णितवती। घूर्णित इत्युक्ते असूयया क्रोधेन च रक्तनयनं घूर्णितम्, घूर्णित इत्युक्ते रक्तनयनेन, रक्तनयनेन एवं पश्यति, ओहो असूया असूया भावेन एवं पश्यति सा पार्वती एवं पश्यति। अत्र प्रदर्शितः मङ्गलाचरणकाले तथा न कर्तव्यं, यतः तदेव भवति, यतः सम्यक् नास्ति, असूयादिकं तु मङ्गलं नास्ति, तथापि मङ्गलमिव आचरन् एतं श्लोकं रचितवान् सः। तेन अर्थात् भवति, यतः तत्र शिवस्य नाम, पार्वत्याः नाम, गङ्गायाः नाम, एतत् सर्वमस्ति, एतत् सर्वम् अर्थात् मङ्गलाचरणं भवति इति चिन्तयित्वा कविकौशलम् एवं भवति। अतः सर्वथा शुभ शुभशब्दान्, भद्र स्वस्ति इत्यादि शब्दान् प्रयुज्य एव मङ्गलम् आचरणीयमिति न, कदा मङ्गलम् अन्यप्रकारेण आचरितुं शक्यते। केवलं ईश्वरस्य स्मरणं भवतु तदेव। अत्र तु परमेश्वरस्य परमात्मनः स्वरूप प्रत्यगात्मनः स्मरणं भवति चेत् कियत् मङ्गलं भवति, अतः अवश्यमेव मङ्गलमस्ति इत्यर्थः। अन्यार्थमपि अग्रे पश्यन्तु, अन्यार्थमपि देवता अनुस्मरणं स्वभावात् विघ्नोपप्लवं ध्यक्षति इत्ययमेव अर्थः। श्लोकं तु अन्यार्थं भवतु, अन्यार्थश्लोकः भवतु, अन्यार्थमपि देवता अनुस्मरणम्, अन्यार्थेनापि देवता अनुस्मरणं भवति चेत् तदपि स्वभावात् मङ्गलाचरणरूपं विघ्नोपशान्तये भवति एव, विघ्नोपप्लवं ध्यक्षति, दहति, नाशयति। हा धूमार्थः इव वह्निः तृणादिकम् इत्यभिप्रायः, यदा धूमार्थः वह्निः तृणादिकम् इत्यभिप्रायः, धूमार्थः वह्निः, वह्निः केनापि प्रकारेण अस्तु, वह्निः सन् तृणादीन् दहति एव। यदि वह्निसम्पर्के तृणादयः भवन्ति चेत् तेषां नाशम् अवश्यं भावि, अतः धूमार्थः, धूमार्थे वह्निः, इदानीम् अग्निप्रज्वलिता धूमार्थे, किन्तु धूमार्थे अग्निः, धूमार्थः अग्निः तृणादिकम् अवश्यं प्रज्वालयति, नाशयति। अतः एवमत्रापि भवति, हरिर्हरति पापानि दुष्टचित्तैरविस्मृतः,
अनिच्छया अभिसंस्पृष्टो देहत्येव हि पावकः, अन्यः श्लोकः तत्त्वदीपने अस्ति। एवमेव अनिच्छया अभिसंस्पृष्टो देहत्येव हि पावकः, पावकः अग्निः, अनिच्छया अभि वयं न इच्छामः अग्निं स्पृष्टुं न इच्छामः, तथापि स्पर्शनं कृतवन्तः। यदि स्पर्शनं कृतवन्तः अग्निः किं करोति? अनिच्छया भी स्पृष्टः अग्निः दहति एव। तो अग्निनः स्वभावं, तत् अग्नेः स्वभावं, अग्नि तो ज्वलति, ज्वालयति एव, प्रकाशयति, ज्वालयति च। अतः एवमेव हरिर्हरति पापानि दुष्टचित्तैरविस्मृतः। हाँ, दुष्टचित्त दोषयुक्ताः खलाः अपि यदि स्मरन्ति चेत्, हरेर स्मरणं कुर्वन्ति चेत् पापानि हरति, पापानि नाशयति। अतः पाप यदि पापी अपि भगवतः ईश्वरस्य स्मरणं क्रियते तो तस्य पापस्य नाशं भवति एव। अतः गीतायामपि एवमेव उक्तम्। एवम् अत्रापि भवति येन केनापि प्रकारेण, यदा कविभिः अन्यैः अन्यैः प्रकारैः मङ्गलमाचरितं, मङ्गलाचरणं भवति एव, एवमेव अत्रापि भवति। अतः व्याख्येयत्वं प्रतिपादितम् उपसंहरति। अतः भाष्यमिदं व्याख्येयमेव, अत्र मङ्गलाचरणमपि अस्ति, विषयः प्रयोजनम् अधिकारी संबंध एतत् सर्वम् अनुबंध चतुष्टयम् अस्ति, मंगलाचरणम् अस्ति। अतः किं निश्चितम्? अस्माकं प्रतिज्ञा अत्र पुनरावर्त्यते, इदं भाष्यं व्याख्येयम्। एतावत् पर्यन्तः ग्रन्थः एतदेव, एतदर्थं अनुबंध चतुष्टययुक्तमिदं भाष्यं, सूत्रानुसारी इदं भाष्यं, अस्मिन् भाष्ये सर्वे गुणाः, भाष्य गुणाः, शिष्टाचार गुणाः, सर्वे गुणाः अत्र विद्यन्ते। अतः इदं भाष्यं व्याख्येयम्। एतावत् पर्यन्त ग्रन्थः अयमेव। इतः परं युष्मदस्मद् प्रत्ययगोचरशब्दस्य अर्थः क्रियते, विषयविषयिणोः इत्यादि आरभ्य। किन्तु भाष्यस्य व्याख्यानम् आवश्यकमिति स्थापितम्। अग्रे अन्यार्थप्रवृत्तेन युष्मदस्मदादिपदद्वयम् अर्थाद् व्याख्यातम्। अत्र युष्मदस्मदादिपदद्वयम् अन्यार्थप्रयुक्तेन व्याख्यातम् इत्युक्ते सर्वोपप्लवरहितः विज्ञानघनः प्रत्यगर्थः इत्यादि शब्दैः युष्मदस्मत् प्रत्ययगोचरयोः विषयविषयिणोः इत्यादि शब्दस्य, युष्मत् अस्मत् प्रत्ययगोचरयोः एतयोः शब्दयोः व्याख्या अभवत्। युष्मदस्मत् प्रत्यय इत्यादि पदद्वयस्य, युष्मदस्मत् प्रत्ययगोचरयोः इति पदद्वयस्य व्याख्यानमपि अतः पुनः पुनः विचारः कर्तव्यः। वयं तु पूर्वमेव ब्रह्मसूत्रभाष्यम् अध्ययिष्यामः। अतः इदानीं ब्रह्मसूत्रभाष्य अध्ययन अनन्तरं यः पुनः विचारः क्रियते एकैकं वाक्यं स्वीकृत्वा, तदेव अत्र प्रवर्तते। इदं तत्र न आगतं, मङ्गलाचरणमस्ति वा न वा, यत् कथम् अस्ति नास्ति इत्यादि विचारः न आगतः। अनुबन्धचतुष्टयस्य सामान्यविचारः तत्र टीकायाम् अस्ति, किन्तु विशेषविचारः अत्र प्रवर्तिता। एवमेव वाक्यार्थविचारः अग्रे प्रचलति। पुनः पश्यामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्ति।